श्रीमद्भगवद्गीता अध्यायदुसरा ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः संजय वाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदौ वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कशमलमिदौ विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यमास्मगमपाथ नैतुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तो तिष्ठपरन्तप अर्जुन उवाच कथं भीष्ममहं संकेत द्रोणै च मधुसूदन इषुभिप्रतियोत्स्यामि पूज्यर्हा परिसूदन हि महानुभावान् श्रेयो भोक्तुं भयेक्षमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् हृदिरप्रदीग्धान् न चैतद्विद्मक्कतरन्नो गरीयो यद्वा जये मय दिवा नो जयेयुः यानेव हत्वा न जिजिविषामस्ति ते वस्थिताः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वान् धर्मसम्मूढचेताः यच्छेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शादिमान् त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यं सञ्जय उवाच एवमुक्त्वा ऋषि केशं गुडाकेश परन्तप नयोत्स इति गोविन्दम् उक्त्वा तूष्णीं बभुवः तमुवाच ऋषि केश प्रहसन्ेव भारत सेनयोर्भयोर्मध्ये विषीदन्तमिदौ वचः श्रीभगवानुवाच अशोचानन्दशोचस्त्वं प्रज्ञावादंश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पण्डिताः नत्वे वाहै जातुनासन् न त्वं नेमे जनाधिपाः न चैव न भविष्यामस् सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारञ तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्यास्तां स्थितिक्षस्व भारत यं हि न व्यथयन्ति ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः अविनाशितु तद्विद्धि येन सर्वमिदन्ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्वभारत य एनौ वेत्ति हन्तारै यश्चैनं मन्यते हतम् उभौ तो न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भवितावान् भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा नित्यै येन कथं स पुरुषः पार्थगङ्घातयतिहन्तिकं वासां जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णा नन्यानि सह्याति नवानि देही नैनैच्छिन्दन्त्य शस्त्राणि नैनन्दहति पावकः न चैनं क्लीदयन्त्यापो न शोषयति मारुतः अक्लेद्योषु विषैव च नित्यस्सर्वगतस्थानुर् अचलोयं सनातनः अव... अव्यक्तोऽयमचिन्तोऽयम् अविकार्योऽयमुच्यते तस्माद्देवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनन् नित्यजातं नित्यं वा मन्यसे मृतम् तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हिध्रु मृत्युर्ध्रुवेजन्ममृतस्य च तस्मादपरिहार्यर्थे न त्वं शोचितुमर्हसि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान् एव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् वदति तथैव चान्यः आश्चर्यवत् चैन्यमन्यश्शुनोति श्रुत्वा पेण वेद चैव कश्चित् देही नित्यमवध्योयन् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष न विकम्पितुमर्हसि धर्म्यादियुद्धा श्रेयो न क्षत्रियस्य न विद्यते चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदुषम् अथ चे धर्म्यं सङ्ग्रामं करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्सी अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य चाकीर्तिर्मरणादतिरिच्यते परतम। मंस्यन्ते यत्त्वा महारथाः एष ये च त्वं बहुमतो भूत्वा यास्य लाघवम् अवाच्यवादांश्च वादांश्च बहून् वदिष्यन्ति निन्दन्तस्तव सामर्थ्यं ततो दुःखतरन् किं हतो वा प्राप्स्यसि स्वर्गै जित्वा वा मोक्षसे महिम् तस्माुत्तिष्ठ कौंतेय युद्धाय कृत निश्चय सुख दुखे लाभा लाभ जया जयो ततो युद्धाय युजस्व नव पापम वापससी एषा भीता सांख्ये बुद्धिर्योगी बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमणाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका एकेह कुरुनन्दन बहुशाखा बुद्धयो व्यवसायिनां यामिमां पुष्पितावाचं प्रवदन्त विपश्चितः वेदवादरताः पार्थ नान्यदस्तीतिवादिनः कामात्मानस्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया परुत चेतसां व्यवसायात्मिका समाधौ न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेमात्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर् मा ते सङ्गोस्त्व कर्मणि कर्माणि त्यक्त्वा धनञ्जय सिद्ध सिद्धो समो भूत्वा समत्वै योग उच्यते दूरे न्यवरं कर्म बुद्धि योगा धनंजय बुद्धौ शरणमन्विच्छ कृपना फलहे तव बुद्धि युक्तो जहातीह उभे सुकृत दुष्कृते तस्माद्योगाय युज्यस्व योग कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयं यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चिला समाधा वचना तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधीक्यं प्रभाषेत किमासीत व्रजेत श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टस्थितप्रज्ञस्तदोच्यते दुःखेष्वनुविग्नमनास्सुखेषु विगतः स्पृहः वीतरागभयक्रोधस्थितधीर्मुनिरुच्यते यः सर्वत्रान्नभिस्नेहस्तत्तत्प्राप्य शुभा शुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संवरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणिन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशी हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंस सङ्गस्तेषुपजायते सङ्गा सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधाद्भवति सम्मोह सम्मोहा स्मृतिविभ्रमः स्मृति बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषयुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवशीर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचीतसोऽशु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावय त शान्तिरशान्तस्य कुतः सुखम् इंद्रियाना भीचरताय यन्मनो निदिधिते तदस्य हर्ति प्रज्ञा वायुर्नावभिवां बसी तस्माद्यस्महाभाहो महाबाहो निसर्वशा इंद्रियान इंद्रियाते भस तस्य प्रद्याप्रतिष्ठिता यानिशा सर्वभूतानां तस्या जागर्ति संयमे यस्य जागृतिभूतानि सा निशा पश्यतो मुनेः आपूर्यमानमचलप्रतिष्ठं समुद्रमापप्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारस्सशान्तिमधिगच्छति एषा ब्राह्मीस्थितिपार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तेकालेऽपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु शुभं भवतु